श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं पञ्चसप्ततितमः सर्गः। ततो ब्रवीन्महातेजः सुग्रीवो वानरेश्वरः अद्य विज्ञापयन् शापि हनुमन्तमिदं वचः। यतो हतकुम्भकर्णः कुमाराश्वनिषूदिताः तेनानि नेदानि नीमुपनिग्रहारं रावणो दातुमर्हति। ये ये महाबला सन्ति लघवश्चप्लवङ्गमाः लङ्गामभिपय अभिपतन्वाशु गृह्ये लकाः प्लवगर्षभाः। हरयो हरिसङ्काशा प्रदग्धुं रावणालयं ततोस्तं गत आदित्ये रौद्रे तस्मिन् निशामुखे लङ्कामभिमुखा सोल्का जग्मुस्ते प्लवगर्षभाः। उल्का हस्तैर्हरिण हरिगणैः सर्वतः समभिद्रुताः आरक्षस्ता विरूपाक्षा सहसा विप्रदुद्रुवुः। गोपुराटप्रतोलीषु चर्यासु विविधासु च प्रसादेषु च संहृष्टा ससृजुस्ते हुताशनम्। तेषां गृहसहस्राणि ददाह हुतभुक्तदा प्रासाद पर्वताकारा पतन्ति धरणीतले। अगुरो दह्यते तत्र परं चैव सुचन्दनम्। मौक्तिका मनयस्निग्धा वज्रं चापि प्रबालकम् प्रवालकम् क्षमं च दह्यते तत्र कौशेयं चापि शोभनम्। आविकं विविधं चौनं काञ्चनं भाण्डमायुधं नानाविकृतसंस्थानं वाजिभाण्डपरिच्छदं गजग्रैवैयक क्षयाश रथमाण्डांश संस्कृतान् तनुत्राणि च योधानां हस्त्यक्षवाणाञ्च चर्म च खड्गाधनूंषि जाबानां स्तोमराङ्कुशक्तयः। रोमजं बालजं चर्म व्याघ्रजं चाण्डजं बहु युक्ता मणिविचित्रांश प्रासादांश समन्ततः विविधानस्त्रसङ्गातानग्निद दहति तत्र वै नानाविधान् गृहान् चित्रान् ददाह हुतभुक्तदा आवासान् राक्षसानां च सर्वेषां गृहगृध्नुनां हेमचित्रतनु तनुत्राणां स्रग्भाण्डां भरधारिणां सीदुपानचलाक्षाणां मदविह्वलगामिनां कान्तालिम्बितवस्त्राणां शत्रुसञ्जातमन्युनां गदाशूलासिहस्तानां खादतां पिबतामपि शयनेषु महार्हेषु प्रसुप्तानां प्रियैः सह त्रस्तानां गच्छतां तूर्णै पुत्रानादाय सर्वतः। तेषां शतसहस्राणि तदा लङ्कानिवासिनाम् अदहत् पावकस्तत्र जज्ज्वाल च पुनः पुनः सारवन्ति महार्हाणि गम्भीरगुणवन्ति च हेमचन्द्रार्धचन्द्राग्नि चन्द्रशालोत्तमानि च तत्र चित्रगवाक्षाणि साधिष्ठानानि सर्वशः। मणिविद्रुमचित्राणि स्पृशन्तीव दिवाकरं क्रौञ्च बर्हिण वर्णानां भूषणानां च निःस्वनैः नादितान्यचलाभानि वेश्यमान्यग्निदाह सः। ज्वलनेन परीतानि तोरणानि च काशिरे विद्युद्भिरिव तद्दानि मेघजालानि घर्मगे ज्वलनेन परीतानि गृहाणि च प्रच्छकाशिरे। दावाग्निदीप्तानि यथा शिखराणि महागिरेः विमानेषु प्रसुप्ताश्च दह्यमाना वराङ्गनाः।
त्यक्ताभरणसंयोगा हाहेत्युच्छैर्विचुक्षुः तत्र च अग्निपरीतानि निपेतुर्भवनान्यपि वज्रिवज्रहतानीव शिखराणि महागिरेः तानि निर्दह्यमानानि दूरतः प्रचकाशिरे हिमवच्छिखराणीव दह्यमानानि सर्वशः हर्म्याग्रैः दह्यमानैश ज्वाला प्रज्वलितैरपि रात्रौ सा दृश्यते लङ्का पुष्पितैरिव किङ्क्षुकैः हस्त्यध्यक्षैर्गजैर् मुक्तैः चतुरगैरपि बभूवलङ्का लोकान्ते भ्रान्तग्राह इवार्णवः अश्वं मुक्तं गजो दृष्ट्वा क्वचिद् भीतोपसर्पति भीतो भीतं गजं दृष्ट्वा क्वचिदश्वो निवर्तते लङ्कायां दह्यमानायां शुशुभे च महोदधिः छाया संसक्तसलिलो लोहितोद इवार्णवे सा बभूव मुहूर्तेन हरिभिर् दीपिता पुरी लोकस्यास्य क्षये गोरे प्रदीप्तेव वसुन्धरा नारी जनस्य धूमेन व्याप्तस्योच्छैर्विने दुषः स्वनो ज्वलनस्तप्तस्य शुशुवे शतयोजनं प्रदग्ध कायन परान् राक्षसान् निगर्दान् बहिः सहसा ह्यत्पतन्ति स्म हरयोतयुयुत्सवः उद्दृष्टं वानराणां च राक्षसानां च निस्वनं दिशो दश समुद्रं च पृथिवीं च व्यनादयन् विशल्यौ च महात्मानौ तावुभौ रामलक्ष्मणौ असम्भ्रान्तौ जगृहतुस्ते उभे धनुषीवरे ततो विस्पारयामास रामस्य धनुरुत्तमं बभूव तुमुलशब्दो राक्षसानां भयावहः अशोभद तदा रामो धनुर्विस्फारयन्महत् भगवानिव संक्रुद्धो भवो वेदमयं धनुः उद्दृष्टं वानराणां च राक्षसानां च निस्वनं ज्याशब्दस्तावुभौ शब्दा वतिरामस्य शुश्रुवे वानरो गुष्टघोषश्च राक्षसानां च निःस्वनः ज्याशब्दश्चापि रामस्य त्रयं व्यापदिशो दश तस्य कार्मुकनिर्मुक्तौ शरैस्तत्पुरगौ पुरगोपुरं कैलासशृङ्गपतितं विकीर्णमभवद् भुवि ततो रामशरान् दृष्ट्वा विमानेषु गृहेषु च सन्नाहो राक्षसेन्द्राणां तुमुलसमपद्यत तेषां सन्नह्यमानानां सिंहनादं च कुर्वतां शर्वरी राक्षसेन्द्राणां रौद्रीव समपद्यत आदिष्टा वानरेन्द्रास्ते सुग्रीवेण महात्मना आसन्नम् द्वारमासाद्य युध्यध्वं च प्लवङ्गमाः यश्चवो विततं कुर्यात् तत्र तत्रात्युपस्थितः सहन्तव्योऽभि संप्लुत्य राजशासनदूषकः तेषु वानरमुख्येषु दीप्तोल्कोज्ज्वल पाणिषु स्थितेषु द्वारमाश्रित्य रावणं क्रोध आविशत् तस्य जृम्भिस् तद्विक्षेपात् व्यामिश्रा वै दिशो दश रूपवानिव रुद्रस्य मन्युर्गात्रैर्गात्रेष्व दृश्यत सकुम्भं च निकुम्भं च कुम्भकर्णात्मजाबुभौ प्रेषयामास संक्रुद्धो राक्षसैर्बहुभिः सह
युयाक्षशोणिताक्षश्च प्रजङ्गः कम्पनस्तथा निर्ययु कौम्बकर्णाभ्यां सह रावणशासनात् शशास चैव ताः सर्वान् राक्षसान् स महाबलान् राक्षसा गच्छताद्यैव सिंहनादं च नादयन् ततस्तु चोदितास्तेन राक्षसा ज्वलिता युधाः लङ्काया निर्ययु वीरा प्रणदन्तः पुनः पुनः राक्षसाम्भूषणस्ताभिर् स्वमिश्च सर्वशः स्वाभिश्च सर्वशः चक्रुस्ते सप्रभं व्योम हरयश्चाग्निभिः सह तत्र ताराधिपस्ता पश्यात् वा ताराणां वा तथैव च तयोराभरणाभा च ज्वलिता ध्याम भासयत् चन्द्राभाभूषणाभा च प्रहानां ज्वलिता च भा हरी राक्षस सैन्यानि व्राजयामास सर्वतः तत्र चार्द्रप्रदीतानां गृहाणां सागरः पुनः बाभिः संसक्तम सलिलश्च चलोमि शुशुभे ध्रुवं पताका ध्वज संयुक्तम् उत्तमासि परश्वदं भीमाश्वरतमातङ्गं नानापत्ति समाकुलं दीप्तशूलगदा खड्गं प्रासतोमरकोर्मुकं तद्राक्षसबलं भीमं घोरविक्रमपौरुषम् देहीत्यन्यो ददात्यन्यो दशामीत्य परः पुनः किं क्लेशयसि तिष्ठेति तत्रान्योन्यं बभाषिरे विप्रलम्बितशस्त्रं च विमुक्तकवचायुधं समुद्यत महाप्रासं मुष्टिशूलसिकुन्तलम् प्रावर्तत महारौद्रं युद्धं वानररक्षसां वानरान् दश सम्प्रेति राक्षसा जग्नुराहवे राक्षसान् दश सप्तेति वानराश् छाभ्यपातयन् विप्रलिम्बत वस्त्रं च विमुक्तकवचस्त्वजं बलं राक्षसमालम्ब्य वानराः पर्यवारयन् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे पञ्चसप्ततितमः सर्गः।